गणेशाय नमः, परमात्मने नमः, राधाकृष्णाभ्यां नमः, समस्त देवदेवीभ्यो नमः। पितासि लोकैश्च चराचरैश्च त्वमैष पूज्यश्च गुरुर्गरीयन् न तत्समोऽस्त्यभ्यधिककुतोऽन्यो लोकत्रयेऽप्य प्रतिमा प्रभाव। ॐ न वेदयज्ञाध्ययनैर्न दानै न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा शक्य अहं निर्लोके द्रष्टुं तदन्येन कुरु प्रवीरा। मत्कर्म कृन्मत्परमो मद्भक्ता सङ्गवर्जिता निर्वैरा सर्वभूतेषु यस्मामेति पाण्डवा। मया वेशमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मता। क्लेशोऽधिकतरस्तेषामव्यक्तासक्तचेतसम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ॐ श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते ज्ञानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्। यत्तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्ये नैव योगेन मां ध्यायन्त उपासते। मयैव मन आदत्स मयि बुद्धिं निवशेष्यसि मयैव अत ऊर्ध्वं न संशयः। अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामेच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अतेतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिता सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। सन्तुष्टः सततं योगे यतात्मा दृढनिश्चयः मयार्पितमनो बुद्धिर्यो मद्भक्ता स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। स च मे प्रियः। ॐ श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम्। अशक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वमिष्टानिष्टोपपत्तिषु। मयि चाननयोगेन भक्तिरव्यभिचारिणी विवेकदिशसेवित्वमर्हतिर्जनसंसदि। अध्यात्मज्ञाननित्यत्वं तत् ज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तमज्ञानं यदतोऽन्यथा। बहिरन्तस्थभूतानामाचारं चरमेव च सूक्ष्मतत्तदभिज्ञेयं दुरस्तं चान्तिके च तत् दुरस्तं चान्तिके च तदम्। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाश्यत विनाश्यन्तं यः पश्यति स पश्यति यः पश्यति स पश्यति। अनादित्वा निर्गुणात्वा परमात्मा यमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। अनादित्वा निर्गुणात्वा परमात्मा यमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सूक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहि तथात्मा नोपलिप्यते। यथा सर्वगतं सूक्ष्म्यादाकाशं नोपलिप्यते सर्वत्रावस्थितो देहि तथात्मा नोपलिप्यते। ॐ परमात्मने नमः। सत्यं सुखे संजयति रजकर्मणि भारत ज्ञानमावृत्य तु तम प्रमादे संजयत्युतः। रजसे प्रलयं यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदं लोकानामलान् प्रतिपद्यते। यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदुत्तमविदं लोकानामलान् प्रतिपद्यते। रजसे प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलयेन तमसि मूढयोनिषु जायते। ॐ ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसा अधो गच्छन्ति तामसा। ओम परमात्मने नमः। मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समते तन् ब्रह्म भूयाय कल्पते। ओम परमात्मने नमः। ओम परमात्मने नमः। श्री गणेशाय नमः। श्री गणेशाय नमः। ओम श्री गणेशाय नमः। आशापाशशतिर्बद्धा कामक्रोधपरायणा इहन्ते कामभोगार्थमन्यायेनार्थसञ्चयन्। इहन्ते कामभोगार्थमन्यायेनार्थसञ्चयन्। ओम तस्मात् छात्रं प्रमाणं ते कार्यकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितो ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। ओम परमात्मने नमः। परमात्मने नमः। परमात्मने नमः। मन प्रसाद सौम्यत्तं मौनमात्मा विनिग्रह भाव संशुद्धिरिति तत्तपो मानसमुच्यते। तपो मानसमुच्यते। ओम ओम तस्सदिति निर्देशो ब्रह्मण्यस्त्रिविधा स्मृता ब्राह्मणास्तेन वेदाश्च यज्ञाश्च वेता पुरा। ओम तस्सदिति निर्देशो ब्रह्मणास्त्रिविधा स्मृता ब्राह्मणास्तेन वेदाश्च यज्ञाश्च वेता पुरा। ओम परमात्मने नमः। ओम काम्यानं कर्मणां न्यासं सन्न्यासं कवयो विदु सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा। ओम सर्वभूतेषु येनैकं भावम् अभ्यमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। सर्वभूतेषु येनैकं भावमभ्यमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। ओम एष नाहङ्कृतो भावो बुद्धिर्यैष न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ओम हत्वापि एतदाग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। ओहं ब्राह्मण क्षत्रिय वेषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणे। ओम प्रभाव स्वैर्गुणे। ओम यत प्रवृत्तिभूतानं येन सर्वमिदं तत् स्वकर्मणा तम् अभ्यर्चा सिद्धिं विन्दति मानवा। यत प्रवृत्तिभूतानं येन सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्चा सिद्धिं विन्दति मानवा। ओम स्वजे कर्मणविरता संसिद्धिं लभते नरा स्वकर्मनिरता सिद्धिं यथा विन्दन्ति तच्छृणु। ओम भक्त्या मामभिजानाति यावान् यस्तास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशाते तदनन्तरम्। भक्त्या मामभिजानाति यावान् यस्तास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। चेतसा सर्वकर्माणि मयि सन्न्यस्य बुद्धियोगमुपाश्रित्य मच्चित्ता सततं भव। चेतसा सर्वकर्माणि मयि सन्न्यस्य बुद्धियोगमुपाश्रित्य मच्चित्ता सततं भव। मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारं न श्रोष्यसि विनङ्क्ष्यसि। ईश्वरः सर्वभूतानां हृदयेशर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। मन्मना भव मद्भक्तो मद्यजे मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे। ओम प्रियोऽसि मे। ओम न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मादन्यः प्रियतरो भवेत्। न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मादन्यः प्रियतरो भवेत्। अद्देश्यते च य इमं धर्मं संवादमापयो ज्ञानयज्ञेन तेनाहमेष्टास्यामिति मे मते। इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाचं न च मां यभ्यसूयते। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुच। ओम माशुत श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। अब कलियुगको बारेमा, कलियुग दाम्पत्य विरचर हेतुर मायैव व्यवहारिके त्रंस्ते पुंस्ते चैरातिर्विप्राते सूत्रमेव अवृत्यान्य दौर्बल्यं पाण्डित्ये चाबलं वचा दाक्ष्यं कुटुम्बभरणं यशोर्थे धर्मसेवनं ब्रह्मविट्छत्रुशूद्राणं यो बलि भविता नृप पाखण्ड प्रचुरे धर्मे दश प्रायेषु राजसु चौर्या नृतवृता हिंसा ननावृत्तेषु वै नृषु दुष्यत्कृष्टा जनपदा वेदा पाखण्ड दूषिता राजान सप्रजा भक्त्या शेनोदरपराधिजा ननान्दृश्याल संवादाद्यनास्त्रैणा खलु नरा शूद्रा प्रतिग्रहीष्यन्ते तपो वेशोपजीविन धर्मं वक्ष्यन्ते धर्मज्ञा अधिरुह्योत्तमासनं न रक्षिष्यन्ते मनुजाथविरौ पितरावपि विद्यातपा प्राणनिरोधमैत्रे तथाभिषेकाव्रतदान जपे नात्यन्तशुद्धिं लभत्यन्तरात्मा यथा हृदयस्ते भगवत्यनन्दे। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा। नमस्ते त्वम्बिके विष्णुं स्वसन्तानयुतां शिवां भूयात् पतिर्मे भगवान् कृष्णस्तु त्वदनुमोदताम्। ॐ ॐ राधाकृष्णाभ्यां नमः, राधाकृष्णाभ्यां नमः, राधाकृष्णाभ्यां नमः। शाम सदा शिवाय नमः, शाम सदा शिवाय नमः, शाम सदा शिवाय नमः। त्रयस्त्रिंशत्कोटिदेवताभ्यो नमः, त्रयस्त्रिंशत्कोटिदेवताभ्यो नमः। समस्त ब्राह्मणेभ्यो नमः, समस्त ब्राह्मणेभ्यो नमः। मातृपित्रे चरणकमलेभ्यो नमः। सन्तमण्डलीभ्यो नमः, समस्त सन्तमण्डलेभ्यो नमः। समस्त भक्तजनेभ्यो नमः, समस्त भक्तजनेभ्यो नमः। गुरुभ्यो नमः, गुरुभ्यो नमः, गुरुभ्यो नमः।